श्री गुरुभ्यो नमः। श्री महागणपतये नमः। श्री महाविष्णवे नमः। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्रमूर्तये नमः। श्री वाल्मीकि मुनिपुंगवाय नमः। अथ नवमः सर्गः। तस्यालयवरिष्ठस्य मध्ये विमलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णम् आयतं योजनं महत् योजनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलम्। मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्रामा हनुमानरिसूदनः। उत्तमं राक्षसावासं हनुमानमलोकयन् आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। चतुर्विषाणे द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसंबाधं रक्षमाणमुदायुधैः। राक्षसेभिश्च पत्नीभिः रावणस्य निवेशनम् आघ्रताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णं तिमिङ्गलझषाकुलं वायुवेगसमाधूतं पन्नगैरिव सागरम्। या हि वैश्रवणी लक्ष्मीर्या चन्द्रे हरिवाहने सा रावणगृहे रम्या नित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वारथी रक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थ वेश्मचान्यत् सुनिर्मितं बहुर्निर्यूहसंयुक्तं ददर्श पवनात्मजः। ब्रह्मणोऽर्थे कृतं दिव्यं दिविजद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम्। परेण तपसा लेभे यत्कुमेरः पितामहात् कुबेरमोजसा जित्वा लेभे तत्राक्षसेश्वरः। ईहामृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रियाम्। मेरुमन्दलसङ्काशैरुल्लिखद्भिरिवाम्बरं कूटागारे शुभागारे सर्वतः समलङ्कृतम्। ज्वलनार्कप्रदेकाशे सुकृतं विश्वकर्मणा हेमसोपानयुक्तं च चारुप्रवरवेदिकम्। जालवातायने युक्तं काञ्चने स्फाटिकैरपि इन्द्रनीलमहानीलामणिप्रवरवेदिकम्। विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्थलेनाभिरिवाजितम्। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम्। कूटागारेर्वराकारे विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यम् आरुरोह महाकपिः तत्रस्थः सर्वतो गन्धं पानभक्षान्नसम्भवम्। दिव्यं सम्मूर्च्छितं जिघ्रन् रूपमन्तमिवानिलं सगन्धस्थं महासत्त्वं बन्धुर्बन्धुविमोत्तमम्। इतहेहीत्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शिवाम्। रावणस्य महाकान्तां कान्तामिमवरस्त्रियं मणिसोपानविकृतां भीमजालविराजितां। स्फाटिकैरावृततलां दन्तान्तरितरूपिकां मुक्तावज्रप्रवालैश्चारूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबाहुस्तमभूषितं समैर्विभिरत्युच्चैः समन्तात् सुविभूषितैः। स्तम्भैः पक्षिरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुथया स्त्रीणां पृथिवीरक्षणाङ्कया। पृथिवीमिव विस्तीर्णां सराष्ट्रग्रहशालिनीं नादितां मत्तविहृदे दिव्यगन्धाधिवासिताम्। परार्ध्यास्तरणोपेतां रक्षोधिपनिषेवितां धूम्रामगुरुधूपेन विमलां हंसपाण्डुराम्। पत्रपुष्पोपहारेण कल्माषेमिव सुप्रभां मनसो मोदजननीं वर्णस्यापि प्रसादिनीं। तां शोकनाशिनीं दिव्यां श्रियस्सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्चपञ्चभिरुत्तमैः। तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्यापि पुरी भवेत्।
सिद्धिर्वेयं परा हि स्यादित्यमन्यतमारुतिः प्रध्यायत इवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महार्थूते दीवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत ततोपश्यत् कुथासेनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृत्तेऽर्धरात्रे तु पालनिद्रावशङ्गतं क्रीडित्वोपरतं रात्रौ प्रसुप्तं बलवत्तदा तत्प्रसुप्तं विरुचे निःशब्दान्तरभूषितं निःशब्दं सभ्रमरं यथा पद्मवनं महत् तासां संवृतदान्तानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोचिषाम् प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षयै पुनः संवृतपत्राणि रात्राविबुभुस्तदा इमानि मुखपद्मानि नियतं मत्तषट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति वा मन्यते श्रीमानुपपत्या महाकपिः मीनैः गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शिशुवेशाला ताभिस्त्रीभिर्विराजिता शरदेव प्रसन्नाद्योस्ताराभिरभिशोभिता स च ताभिः परिवृतः शुशुभे राक्षसादिपः यथा शुरुपतिः श्रीमास्ताराभिरिव संवृतः यांश्च वन्तेऽम्बरात्ताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव संव्यक्तं महतीनां शुभार्चिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तकचपीनस्त्रप्रकीर्णवरभूषणाः पानं व्यायामकालेषु निद्रोपहतचेतसः व्यावृत्ततिलकाः काश्चित् उत्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काश्चित् परमयोषिताः मुक्ताहारवृताश्चान्याः काश्चित् प्रस्रस्तवाससः व्याव्युद्धरशनाधामाः किशोर्य इव वाहिताः अकुण्डलधराश्चान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः पुल्लालता इव महावने चन्द्रांशुकिरणाभाश्चाहाराः कासाञ्चिदुद्गताः हंसा इव बभुःसुप्तास्तनमध्येषु योषिताम् अपरासाञ्च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाभवन् हंसकारण्डवोपेताश्चक्रवाकोपशोभिताः आपगा इव तारेजुर्जगनेः पुलिनीरिव किङ्किणीजालसङ्काशास्ताहे मयुमुलाम्बुजाः भावग्राहा यशस्तीरा सुप्तानद्य इवाबुभुः मृदुष्वङ्गेषु कासाञ्चित् कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासाञ्चित् मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे बबल्वुश्चात्र कासाञ्चित् कुण्डलानि शुभार्चिषां मुखमारुतसङ्कम्पे मन्दं मन्दं च योषिताम् शर्करासवगन्धः स प्रकृत्या सुरभिः सुखः तासां वदननिश्वासः सिषेवे रावणं तदा रावणाननशङ्काश्च काश्चित् रावणयोषितः मुखानि च सपत्नीनाम् उपाजिघ्नन् पुनः पुनः अत्यर्थं सक्तमनसो रावणेता वरस्त्रियः अस्वतन्त्रा सपत्नीनां प्रियमेवाचरंस्तदा बाहूनुपनिधायान्याः पारिहार्यविभूषितान् अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्या तस्याः काचित् पुनर्भुजम् अपरा तुङ्कमन्यस्या तस्याश्चाप्यपरा कुचौ ऊरूपाशुकटे पृष्ठम् अन्योन्यस्य समाश्रिताः परस्पर निविष्टाङ्गो मदस्नेहमशानुगाः अन्योन्यस्याङ्गसंस्पर्शात् प्रेयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वा सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे शुशुभे मत्तषट्पदा लतानां माधवे मासे फुल्लानां वायुसेवनात् अन्योन्यमाला घटितं संसक्तकुसुमोच्चयम् प्रतिवेष्टितसुस्कन्धम् अन्योन्यभ्रमराकुलम्
आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकशक्य आधातुं भूषणाङ्गाम्बरसृजाम् रावणे सुखसंविष्टे तास्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रेक्षन्तो निमिषा इव राजर्षिर्विप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसां चाभवन् कन्यास्तस्य कामवशङ्गताः युद्धकामेन ताः सर्वा रावणेन हृतास्त्रियः समदा मदनेनैव मोहिताः काश्चिदागताः न तत्र काश्चित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजान्तु न चाकुलेन न च हीनरूपा न दक्षिणानानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा महाराक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सुचिन्तयदात्तरूपो ध्रुवं विशिष्टा गुणतो हि सीता अथायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्यकर्म इति सुन्दरकाण्डे नवमः सर्गः। अथ दशमः सर्गः। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम् अवेक्षमाणो हनुमान् ददर्श शयनासनं दान्तकाञ्चनचित्राङ्गैर्वैडूर्यश्च वरासनैः महारास्तरणोपेतैरुपपन्नं महाधनैः तस्य चैकदमे देशे दिव्यमालोपशोभितं ददर्श पाण्डुरं छत्रं ताराधिपतिसन्निभं जातरूपपरिक्षिप्तं चित्रभानोः समप्रभम् अशोकमालाविदधं ददर्श परमासनं वारुव्यजनहस्ताभिर्भिज्यमानं समन्ततः गन्धैश्च विविधैर्जुष्टं वरधूपेन धूपितं परमास्तरणास्तीर्णामाविकाजिनसंवृतं दामभिर्वरमाल्यानां समन्तादुपशोभितं तस्मिन् जीमूतसङ्काशं प्रदीप्तोज्ज्वलकुण्डलं लोहिताक्षं महाबाहुं महारजतवाससं लोहितेनानुलिप्ताङ्गं चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदं सतटिद्गणम् व्रतमाभरणे दिव्यै स्वरूपं कामरूपिणं सवृक्षवनगुल्माढ्यं प्रसुप्तमिव मन्दरं क्रीडित्वोपरतं रात्रौ वराभरणभूषितं प्रियं राक्षसकन्यानां राक्षसानां सुखावहं पीत्वापि परतं चापे ददर्श समहाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपं निःश्वसन्तं यथा नागं रावणं वानरोत्तमः आसाद्य परमोद्विग्नः सोपासर्पः सुभेदवत् अथारोगणमासाद्य वेदिकान्तरमाश्रितः क्षीबं राक्षसशार्दूलं प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनं शुभम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदसन्नद्धौ ददर्श समहात्मनः विक्षिप्तो राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रे आपीडनकृतौ रणौ वज्रो लिखितपेनांसौ विष्णुचक्रपरीक्षतौ पेनौ समसुजातांसौ सङ्गतौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ सुङ्गुलीयकलक्षितौ संहतौ परिघाकारो वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विभोरगौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन परार्थेन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्रीविमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्वा देवदानवराविणौ ददर्शतकपिस्तस्य बाहू शयनसंस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां स परिपूर्णाभ्याम् उभाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः च्यूतपुन्नागसुरभिर्वकुलोत्तमसंयुतः मृष्टान्नरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षसराजस्य निश्चक्राममहामुखात्
शयानस्य विनिश्वासः पूरयन्निव तद्ग्रहम् मुक्तामणिविचित्रेण काञ्चनेन विराजिता मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननं रक्तचन्दनदिग्धेन तथा हारेण शोभिना पीनायतविशालेन वक्षसाभिविराजिता पाण्डुरेणापविद्धेन क्षौमेण क्षतजेक्षणं महारेण सुसंवेदं पीतेनोत्तरवाससा माशराशिप्रतीकाशं निःश्वसन्तं भुजङ्गवत् गाङ्गे महति तूयान्ते प्रसुप्तमिव कुञ्जरं चतुर्भिः काञ्चने दीपै दीप्यमानं चतुर्दिशं प्रकाशे कृतसर्वाङ्गं मेघं विद्युद्गणैरिव पादमूलगताश्चापि ददर्श सुमहात्मनः पत्नी सप्रियभार्यस्य तस्य रक्षः पदे गृहे शचिप्रकाशवदना वरकुण्डलभूषणाः आम्लानमाल्याभरणा ददर्श हरियूथपः नृत्यवादित्रकुशला राक्षसेन्द्रभुजाङ्कगाः वराभरणधारिण्यो निषण्णा ददृशे कपिः वज्रवैडूर्यगर्भाणि श्रवणान्तेषु योषितां ददर्श तापनीयानि कुण्डलान्यङ्गदानि च तासां चन्द्रोपमैर्वक्त्रैः शुभैर्ललितकुण्डलैः विरराजविमानं तन्नभस्तारागणैरिव मदव्यायामखिन्नास्ता राक्षसेन्द्रस्य योषितः तेषु तेष्ववकाशेषु प्रसुप्तास्तनुमध्यमाः अङ्गहारैस्तथैवान्या कोमले नृत्यशालिनी विन्यस्तशुभसर्वाङ्गे प्रसुप्ता वरवर्णिनी काचिद्वीणां परिष्वज्य प्रसुप्ता सम्प्रकाशते महानदीप्रकीर्णेव नलिनी पोतमाश्रिता अन्या कक्षगतेनैव मड्डुकेनासिते क्षणा प्रसुप्ता भामिनी भाति बालपुत्रेव वत्सला पटहं चारु सर्वाङ्गे न्यस्य शेते शुभस्तनी चिरस्य रमणं लब्ध्वा परिष्वज्येव कामिनी काचिद्वीणां परिष्वज्या सुप्ता कमललोचना परं प्रियतमं गृह्य स्वकामेव हि कामिनी विपञ्चीं परिगृह्यान्या नियता नृत्यशालिनी निद्रावशमनुप्राप्ता सह कान्तेव भामिनी अन्या कनक संकाशे मधुपीनैर्मनोरमैः मृदङ्गं परिविध्याङ्गैः प्रसुप्ता मत्तलोचना भुजपाशान्तरस्थेन कक्षगेन कृशोदरी पणवेन सहारिन्द्या सुप्ता मदकृतश्रमा डिण्डिमं परिगृह्यान्या तथैवासक्तडिण्डिमां प्रसुप्ता तरुणं वत्सम् उपगुह्येव भामिनी काचिदाडम्बरं नारी भुजसम्भूमपीडितं कृत्वा कमलपत्राक्षी प्रसुप्ता मदमोहिता कलशेमपविध्यान्या प्रसुप्ता भाति भामिनी वसन्ते पुष्पशबला मालेव परिमार्जिता पाणिभ्यां च कुचौ काचित् सुवर्णकलशोपमौ उपगुह्या बला सुप्ता निद्राबलपराजिता अन्या कमलपत्राक्षी पूर्णेन्दुसदृशानना अन्या मालिङ्ग्यशुश्रूणिं प्रसुप्ता मदविह्वला आतोद्यानि विचित्राणि परिष्वज्यवरस्त्रियः निपीड्य च कुचैः सुप्ताः कामिन्यः कामुकानिव तासामेकान्तमिन्यस्ते शयानां शयने शुभे ददर्श रूपसम्पन्नाम् अथ तां सकपिस्त्रियम् मुक्तामणिसमायुक्तैर्भूषणैः सुविभूषितां विभूषयन्तीमिवचः स्वस्त्रिया भवनोत्तमं गौरी कनकवर्णाभाम् इष्टामन्तपुरीश्वरीं कपिर्मण्डोदरीं तत्र शयानां चारुरूपिणीं सतां दृष्ट्वा महाबाहो भूषितां मारुतात्मजः तर्कयामास सीतेति रूपयौवनसम्पदा हर्षेण महता युक्तो ननन्दहरियूथपः आस्फोटयामास चुचुम्बपुच्छं ननन्दचक्रेण जगौ जगाम
स्तम्भानरोगन्निपपातभूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम्। इति सुन्दरकाण्डे दशमः सर्गः। अथ एकादशः सर्गः। अवधूय च तां बुद्धिं बभूवावस्थितस्तदा जगाम चापरां चिन्तां सीतां प्रति महाकपिः। न रामेण वियुक्ता सा स्वप्तुमर्हति भामिनी, न भोक्तुं नाप्यलङ्कर्तुं न पानमुपसेवितुं, नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं, न हि रामसमः कश्चिद् विद्यते त्रिदशेष्वपि। अन्येयमिति निश्चित्य भूयस्तत्र चचारसः, पानभूमौ हरिश्रेष्ठा सीता सन्दर्शनोत्सुकः। क्रीडितेन पराः क्लान्ता गीतेन च तथा पराः, नृत्येन च पराः क्लान्ता पानविप्रहतास्तथा। मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः, तथास्तरणमुख्येषु सन्निष्ठाश्चापरास्त्रियः। अङ्गराणां सहस्रेण भूषितेन विभूषणैः, रूपसंलापशालेन युक्तगीतार्थभाषिणा। देशकालाभियुक्तेन युक्तवाक्याभिधायिना, रताधिकेन संयुक्तां ददर्श हरियूथपः। अन्यत्रापि वरस्त्रीणां रूपसंलापशायिनां सहस्रं युवतीनां तु प्रसुप्तं स ददर्शः। देशकालाभियुक्तं तु युक्तवाक्याभिधायितत्, रताविरतसंसुप्तं ददर्श हरियूथपः। तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः, गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषः। स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं, करेणाकरेणुभियथारण्ये परिकीर्णो महाद्विपः। सर्वकामैरुपेताञ्च पानभूमिं महात्मनः, ददर्श कपिशार्दूलस्तस्य रक्षः पदे गृहे। मृगाणां महिषाणां च वराहाणां च भागशः, तत्र न्यस्तानि मांसानि पानभूमौ ददर्श सः। रोक्मेषु च विशालेषु भाजनेष्वप्यभक्षितान्, ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा। वराहवार्धेन सकान् दधिसुवर्चलायुतान्, शल्यान् मृगमयूरांश्च हनुमानन्ववीक्षतान्। प्रकलान् विविधांश्चागान् चषकानर्धभक्षितान्, महिषानेकशल्यांश्च मेषांश्च कृतनिष्ठितान्। लेह्यानुच्चावचान् पेयान् भोज्यानुच्चावचानि च, तथाम्ललवणोत्तंसैर्विधैरागखाण्डवैः। महानूपुरकेयूरैरपविद्धैर्महाधनैः, पानभाजनविक्षिप्तैः फलैश्च विविधैरपि। कृतपुष्पोपहाराभूरधिकां पुष्यति श्रियं, तत्र तत्र च विन्यस्तैः हृश्लिष्टशयनासनैः। पानभूमिर्विना वह्निं प्रदीप्तेवोपलक्ष्यते, बहुप्रकारैर्विविधे मलसंस्कारसंस्कृतैः। मांसे कुचलसंयुक्तैः पानभूमिगतैः पृथक्, दिव्याः प्रसन्ना विविधाः सुराः कृतसुरा अपि। शर्करासवमाध्वीकाः पुष्पासवफलासवाः, वासचूर्णैश्च विविधे मृष्टास्तैस्तैः पृथक् पृथक्। सन्तता शुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः, हिरण्मयैश्च कलशैर्भाजनैः स्फाटिकैरपि। जाम्बूनदमयैश्चान्यैः करकैरभिसंवृता, राजतेषु च कुम्भेषु जाम्बूनदमयेषु च। पानश्रेष्ठां तथा भूमिं कपिस्तत्र ददर्श सः, सोपशच्छातकुम्भानि सीधोर्मणिमयानि च। तानि तानि च पूर्णानि भाजनानि महाकपिः, क्वचिदर्धावशेषाणि क्वचित् पीतान्यशेषतः। क्वचिन्नैव प्रपीतानि पानानि स ददर्शः, क्वचित् भक्ष्यांश्च विविधान् क्वचित् पानानि भागशः। क्वचिदर्थावशेषाणि पश्यन् वै विचचारः, शयनान्यत्र नारेणां शून्यानि बहुधा पुनः। परस्परं समाश्लिष्य काश्चित् सुप्ता वराङ्गनाः, काचिच्च वस्त्रमन्यस्य अपहृत्योपगुह्य च, उपगम्या बलासक्ता निद्रा बलपराजिता। तासामुच्छ्वासवातेन वस्त्रं माल्यं च गात्रजं, नात्यर्थं स्पन्दते चित्रं प्राप्य मन्दमिवानिलं। चन्दनस्य च शीतस्य सीधोर्मधुरसस्य च,
विविधस्य च माल्यस्य पुष्पस्य विविधस्य च बहुधा मारुतस्तस्य गन्धं विविधमुद्वहन् स्नानानां चन्दनानां च धूपानां चैव मूर्च्छितः प्रभवौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्रान्याः काश्चित् कृष्णावराङ्गनाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासां निद्रावशत्वाच्च मदनेन विमूर्च्छितम् पद्मिनीनां प्रसुप्तानां रूपमासीत् यथैव हि एवं सर्वमशेषेण रावणान्तःपुरं कपिः ददर्श स महातेजा न ददर्श च जानकीं निरीक्षमाणश्च ततस्तात्र्यः स महाकपिः जगामहतीं शङ्कां धर्मसाध्वसशङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु मात्यर्थं धर्मलोपं करिष्यति न हि मे परदाराणां दृष्टिर्विषयवर्तिनी अयं चात्र मया दृष्टः परदारपरिग्रहः तस्य प्रादुरभूच्चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी कामं दृष्ट्वा मया सर्वं विश्वस्ता रावणस्त्रियः न तु मे मनसा किञ्चित् वैकृत्यमुपपद्यते मनो हि हेतुः सर्वेषामिन्द्रियाणां प्रवर्तने शुभाशुभास्वस्थासु तच्च मे सुव्यवस्थितम् नान्यत्र हि मया शक्या वैदेही परिमार्गितुं स्त्रियो हि स्त्रीषु दृश्यन्ते सदा सम्परिमार्गणे यस्य सत्त्वस्य या योनिस्तस्यां तत्परिमार्गते न शक्यं प्रमदा नष्टा मृगेषु परिमार्गितुं तदिदं मार्गितं तावच्छुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् नैवापश्यत जानकीं तामपश्यन् कपिस्तत्र पश्यंश्चान्या वरस्त्रियः अपक्रम्य तदा वीरः प्रस्थातुमुपचक्रमे स भूयः सर्वतः श्रीमान् मारुतिर्यत्नमाश्रितः आपानभूमिमुत्सृज्य तां विजेतुं प्रचक्रमे इति 11 सर्गः। अथ 12 सर्गः। सतस्य मध्ये भवनस्य संस्थितो रताग्रहान् चित्रग्रहान् निशाग्रहान् जगामसेतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनाम् स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां ध्रुवं न सेता ध्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली सा राक्षसानां प्रवरेण जानके स्वशीलसंरक्षणतत्परा सती अनेन नूनं प्रतिदुष्टकर्मणा हता भवेदार्यपथे परे स्थिता विरूपरूपा विगता विवर्चसो महाननादीर्घविरूपदर्शनाः समीक्षता राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वाखिनमाप्य पौरुषं बृहत्य कालं सह वानरैश्चिरं न मेऽस्ति सुग्रीवसमीपगा गतिः सुतीक्ष्णं दण्डो बलवांश्च वानरः दृष्टमन्तः पुरं सर्वं दृष्ट्वा रावणयोषितः न सीता दृश्यते साध्वे वृथा जातो मम श्रमः किन्नु मां वानराः सर्वे गतं वक्षन्ति सङ्गताः गत्वा तत्र त्वया वीरा किं कृतं तद्वदस्वनः अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपाशिष्ये कालस्य व्यतिवर्तने किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सह गतं पारं समुद्रस्य वानराश्च समागताः अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखं भूयस्तत्र विजयिष्यामि न यत्र विजयः कृतः अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः कर्म यच्च करोति सः तस्मादनिर्वेदकरं यत्नं चेष्टेऽहमुत्तमम् अदृष्टांश्च विचेष्यामि देशान् रावणपालितान् आपानशाला विजितास्तथा पुष्पगृहाणि च चित्रशालाश्च विजिता भूयः क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे
भूमिग्रहाश्चैत्यग्रहान् ग्रहातिग्रहकानपि उत्पतन् निपतंश्चापि तिष्ठन् गच्छन् पुनः क्वचित् अपबृण्वंश्च द्वाराणि कपाटान्यवघट्टयन् प्रविशन् निष्पतंश्चापि प्रपतन्नुत्पतन्निव सर्वमप्यवकाशं सा विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नामकाशः स विद्यते रावणान्तःपुरे तस्मिन् यङ्कपिर्न जगाम सः प्राकारान्तरवीथ्यश्च वेदिकाश्चैत्य संश्रयाः शुभ्राश्च पुष्करिण्यश्च सर्वं तेनावलोकितं राक्षस्यो विविधाकारा विरूपा विकृतास्तथा दृष्टा हनुमता तत्र न तु सा जनकात्मजा रूपेण प्रतिमालोके परा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र न तु सा जनकात्मजा प्रमथ्यराक्षसेन्द्रेण नागकन्या बलाधृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपशंस्त्वां महाबाहो पश्यंश्चान्या वरस्त्रियः विषसाद महाबाहुर्हनुमान् मारुतात्मजः उद्योगं वा नरेन्द्राणां प्रवनं सागरस्य च व्यर्थं वीक्षा निरसुतश्चिन्तां पुनरुपागतः अवधीय विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः। इति सुन्दरकाण्डे 12 सर्गः। त्रयोदशः सर्गः। विमानात् संक्रम्य प्राकारं हरयोतपा हनुमान् वेगवानासीत् यथा विद्युद्घनान्तरे सम्परिक्रम्य हनुमान् रावणस्य निमेषनान् अदृष्ट्वा जानकीं सीत्वानुब्रवीत् वचनं कपिः भूयिष्ठं लोलितालङ्का रामस्य चरता प्रियं हि पश्यामि वैदेहीं सीतां सर्वाङ्गशोभनां पल्वलानि तडागानि सरांसि सरितस्तथा नद्योऽनुपवनान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न च पश्यामि जानकीम् इह सम्पादिना सीता रावणस्य निमेषने आख्याता गृद्धराजेन न च सा दृश्यते न किं नु सीता तवैदेही मैथिली जनकात्मजा प्रतिष्ठेत विवशा रावणेन कृताबलात् क्षिप्रमुत्पततो मन्ये सीता मादाय रक्षसः बिभ्यतो रामबाणानामन्तरापतिता भवेत् अथवा ह्यमाणायाः पतिसिद्ध निषेविते मन्ये पतितमार्याया हृदयं प्रेक्षसागरं रावणस्योरुवेगेन भुजाभ्यां पीडितेन च तया मन्ये वशालाक्षा त्यक्तं जीवितमार्या उपर्युपरि सा नूनं सागरं क्रमतस्तदा विचेष्टमाना भेदां समुद्रे जनकात्मजा आहो क्षुद्रेण चानेन रक्षन्ते शीलमात्मना बन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिर्विरथितेक्षणा दुष्टा दुष्टभावाविर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिं पद्मपत्रनिभेक्षणं रामस्य ध्यायति मुक्तं पञ्चत्वं कृतनागताः रामलक्ष्मणेत्येवं भायोद्दीकीति मैथिली विलप्य भूवैदेही न्यस्तदेहा भविष्यति अथवा नियता मन्ये रावणस्य निवेशने विषम्लालप्यते बाला पञ्चस्थेव सारिका जनकस्य कुले जाता रामपत्नी सुमध्यवा कथमुत्पलपत्राक्षे रावणस्य वशं प्रचेत् विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुं क्षमं निवेद्यमाने दोषस्यानिवेदने कथन्नु खलु कर्तव्यं क्षमं प्रतिभाति मे अस्मिन्नेवं गते काले प्राप्तकालं क्षमं च भवेदिति मतिं भूयो हनुमान् प्रविचारयन् इति सीतां दृष्ट्वाहं वानरेन्द्रपुरीमितः गमिष्यामि ततः कूमे पुरुषार्थो भविष्यति ममेदं लङ्घनं व्यर्थं सागरस्य भविष्यति प्रवेशश्चैव लङ्कायां राक्षसानां च दर्शनं किं वा वक्षति सुग्रीवो हरयो वापि सङ्गताः किष्किन्धामनुसम्प्राप्तं तौ वा दशरथात्मजो गत्वा प्रीतिकाकुत्स्थं वक्षामि परुषं वचः न दृष्टेति मया सीता सतस्तिक्षति जीवितम् पुरुषं दारुणं तीक्ष्णं क्रूरमिन्द्रियतापनं सीतानिमित्तं दुर्वाक्यं श्रुत्वा स न भविष्यति तन्तुकृत्सगतं दृष्ट्वा पञ्चत्वगतमानसं प्रशानुरक्तमेधावेन भविष्यति लक्ष्मणः विनष्टौ भ्रातरो श्रुत्वा भरतोऽपि मरिष्यति भरतं च मृतं दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान्वतां समीक्षाता न भविष्यन्ति मातरः कौसल्या सुमित्रा च कैकेयी च नपुंसयः कृतज्ञः सत्यसन्धश्च सुग्रीवः प्लवगादिपः रामं तथागतं दृष्ट्वा ततस्तिक्षति जीवितम् दुर्मनावधितादीना निरानन्दा तपस्विनी पीडिता भक्तशोकेन रुमातिक्षति जीवितं बालयेन तु दुःखेन पीडिता शोककर्षता पञ्चत्वमागता राज्ञी तारापि न भविष्यति माता पित्रो विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदस्तस्माद् विजयिष्यति जीवितं भर्तृजेन तु दुःखेन विभूता वनोकसा शरांसु विहनिष्यन्ते तलेन्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना
लालिताः कपिनाथेन प्राणाः तिक्षन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडावनु भविष्यन्ते समेत्य कपिकुञ्जराः सत्प्रदाराः सामात्याः भर्तृव्यसनपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेषु विषमेषु च विषमुद्बन्धनं वापि प्रवेशं दुरनस्य वा उपवासमथो शत्रं प्रचरिष्यन्ति वानराः घोरमारोदनं मन्ये गते मयि भविष्यति इक्ष्वाकुकुलमान नाशाश्चैव वनूकसाम् सोऽहं नैव गमिष्यामि किष्किन्धां नगरे मितः नैषक्ष्याम्यहं द्रष्टुं सुग्रीवं मैथिलीं विना मय्यगच्छति देहस्ते धर्मात्मानो महारथो आशयातो धरिष्येते वानराश्च तरस्विनः स्तादानो मुखादानो नियतो वृक्षमूलिकः वारप्रस्थो भविष्यामि च दृष्ट्वा जनकात्मजां सागरानोपजे देशे बहुमूलफलोदके चितिं कृत्वा प्रवेक्ष्यामि समिद्धमरणे सुतम् उपविष्ट्य वा सम्यक् लिङ्गिनं साधयिष्यतः शरीरं भक्षयिष्यामि वायसाश्वापदानि च इदमप्रशभिर्दृष्टं निर्याणमिति मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानिकीं सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्नाचररात्राय मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेतः प्रतिगमिष्यामि ताम दृष्ट्वा सिरेक्षणां यदि तु प्रतिगच्छामि सीतामनधिगम्यताम् अंगदः सहितः सर्वैः वानरेण भविष्यति विनाशे बहवो दोषा जीवन् प्राप्नोति भद्रकं तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति संगमः एवं बहुविधं दुःखं मनसा धारयन् भूनाद्यगच्छत्तदा पारं शोकस्य कपिकुञ्जरः ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः रावणं वा वधिष्यामि दशग्रीवं महाबलं काममस्तु तथा सीता प्रत्याचरणं भविष्यति यथ वैनं समुत्क्षिप्य उपर्युपरि सागरं रामायोपहरिष्यामि पशुं पशुपतेरिव इति चिन्ता समापन्नः सीतामनधिगम्यताम् ध्यानयोगपरीतात्मा चिन्तयामास वानरः यावत् सीतां न पश्यामि रामपत्नीं यशस्विनीं तावदेतां पुरीं लङ्कां विचिनोमि पुनः पुनः सम्पाद्य वचनाच्चापि रामं यत्यानयाम्यहम् अपश्यद् राघवो भार्यां निर्दहीत् सर्ववानरान् इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चापि महतीयं महाद्रुमा इमामधिगमिष्यामि न हीयं विचिता मया वसूनृद्यान् तथादित्या अश्विनो मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसां शोकवर्धनः जित्वा तु राक्षसान् देवीमिक्ष्वाकुकुलनन्दिनीं सम्प्रदास्यामि रामाय सिद्धेमिव तपस्विने समुहूर्तमिव ध्यात्वा चिन्ता विग्रथितेन्द्रियः उदतिष्ठन् महाबाहुर्हनुमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्राग्निमरुद्गणेभ्यः सतेभ्यस्तनमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वा समालोक्य सुशोकमणिकां प्रति स गत्वा मनसां पूर्वम् अशोकमणिकां शुभाम् उत्तरं चिन्तयामास वानरो मारुतात्मजः ध्रुवन्तु रक्षोबोला भविष्यति वनाकुला अशोकमणिका पुण्या सर्वसंस्कारसंस्कृता रक्षिणश्चात्र विहिता नूनं रक्षन्ति पादपान् भगवानपि विश्वात्मानातिक्षोभं प्रवायति प्रक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं दिशन्तु मे सर्वे देवाः सर्षिगणास्त्विह ब्रह्मा स्वयंभूर्भगवान् देवाश्चैव तपस्विनः सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः पाशास्तश्च सोमादित्यो तथैव च अश्विनौ च महात्मानो मरुतः सर्वैव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्येऽप्यदृष्टाः पथिगोचराः तदिन्नसं पाण्डुरतन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं कृक्षेतदार्यावदनं कदान्महं प्रसन्नताराधिपतुल्यवर्चसं क्षुद्रेण हीनेन नचं समूर्तिना सुदारुणालङ्कृतवेषधारिणा बलाविभूता ह्यबला तपस्विनी कथं नु मे दृष्टिपथेद्य सा भवेत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 14 सर्गः। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र प्रभुः पादारविन्दार्पणमस्तु। ओम स्वस्ति।